सर्वविधं हि सत्सङ्गः लभ्यते निश्चितं जनैः अतः सदैव सत्सङ्गः करणीयो मुमुक्षुभिः सत्सङ्गः स्थापितस्तस्मात् दिव्योऽयं परब्रह्मणा स्वामिनारायणेनेह साक्षादेवावतीर्य च सत्सङ्गस्यास्य विज्ञानं मुमुक्षूणां भवेदिति शास्त्रं सत्सङ्गदीक्षेति शुभाशयात् विरच्यते सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः सत्यस्य च गुरुसङ्गः सच्छास्त्राणां तथैव च विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणं कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः दीक्षेति दृढसङ्कल्पः सश्रद्धं निश्चयोचलः सम्यक् समर्पणं प्रीत्या निष्ठाव्रतं दृढाश्रयः शास्त्रेऽस्मिन् ज्ञापिता स्पष्टम् आज्ञोपासनपद्धतिः परमात्मा परब्रह्म सहजानन्ददर्शिता सत्सङ्गाधिकृता सर्वे सुखाधिकारिणः सर्वे हा ब्रह्मविद्यायां कार्यश्चैव नरास्तथा नैवं न्यूनाधिकत्वं स्यात् सत्सङ्गे लिङ्गभेदतः स्वस्वमर्यादया सर्वे भक्त्या मुक्तिं समाप्नुयुः सर्ववर्णगता सर्वानाय सर्वे नरास्तथा सत्सङ्गे ब्रह्मविद्यायां मोक्षे सदाधिकारिणः न न्यूनाधिकता कार्या वर्णाधारेण करिचित् त्यक्त्वा स्ववर्णमानं च सेवाकार्यामितः समयि जात्या नैव महान् कोऽपि नैव न्यूनस्तथायकः जात्या क्लेशो न कर्तव्यं सुखं सत्सङ्गमाचरेत् सर्वेऽधिकारिणो मोक्षे गृहीणस्य गिरोऽपि च सन्न्यूनाधिकता तत्र सर्वे भक्त्या यतः प्रभो स्वामिनारायणे धन्यदृढपरमभक्तये गृहीत्वाश्रयदीक्षाया मन्त्रं सत्सङ्गमाप्नुयात् तथ्योऽस्मि पूर्णकामोऽस्मि निष्पापो निर्भयः सुखी अक्षरगुरुयोगेन स्वामिनारायणाश्रयात् आश्रयेन् सहजानन्दं हरिं ब्रह्माक्षरं तथा गुणातीतं गुरुं प्रीत्या मुमुक्षु स्वात्ममुक्तये काशजां द्विगुणां मालां कण्ठे सदैव धारये सत्सङ्गं हि समाश्रित्य सत्सङ्गनियमांस्तथा गुरुं ब्रह्मस्वरूपं तु विना न सम्भवेत् भवेत् तत्त्वतो ब्रह्मविद्यायां साक्षात्कारो हि जीवने उत्तमो निर्विकल्पश्च निश्चयं परमात्मनः न स्वात्मब्रह्मभावोऽपि ब्रह्माक्षरं गुरुं विना नैवाग्नितत्त्वतो भक्तिं परमानन्दप्रापणं नापि त्रिविधतापानां नाशो ब्रह्म गुरुं विना अतः समाश्रये नित्यं प्रत्यक्षमक्षरं गुरुं सर्वसिद्धिकरं दिव्यं परमात्मानुभावकं सर्वदुर्व्यसनं त्याज्यं सर्वैः सत्सङ्गिनी सदा अनेकरोगदुःखानां कारणं व्यसनं यतः सुरागं
सूक्ष्मचौर्यं